चन्द्रकण्णरूपेण संस्था नमस्तस्यै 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 नमो नमः। ॐ देवी चन्द्रकण्णायै नमः। अतो देवी सर्वभूतेषु मा चन्द्रकण्णरूपेण संस्था नमस्तस्यै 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 नमो नमः। ॐ देवी चन्द्रकण्णायै नमः। अतो देवी सर्वभूतेषु मा चन्द्रकण्णरूपेण संस्था नमस्तस्यै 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 नमो नमः। ॐ देवी चन्द्रकण्णायै नमः। अतो देवी सर्वभूतेषु मा चन्द्रकण्णरूपेण संस्था नमस्तस्यै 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 नमो नमः। ॐ देवी चन्द्रकण्णायै नमः। अतो देवी सर्वभूतेषु मा चन्द्रकण्णरूपेण संस्था नमस्तस्यै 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 नमो नमः। ॐ देवी चन्द्रकण्णायै नमः। अतो देवी सर्वभूतेषु मा चन्द्रकण्णरूपेण संस्था नमस्तस्यै नमस्तस्यै